अथ द्वादशोऽध्यायः। सूत उवाच ततः पूरूरवाजज्ञे इळायां कथयामि वः बुधपुत्रोऽधिधर्मात्मा यज्ञकृदान तत्परः सुद्युम्नो नाम भूपालः सत्यवादी जितेन्द्रियः सैन्धवं हयमारुह्य चचार मृगयां वने युधः कतिपयामात्यैः दर्शितश्चारुकुण्डलः धनुराजगवं बद्ध्वा बाणशङ्खं तदाद्भुतं सभ्रमन् तद्वनो देशे हन्यमानोरुरुन्मृगान् शाशाचक्षूकरांश्चैव खड्गांश्च गवयांस्तदा शरभान् महिषांश्चैव सामरान् वनकुक्कुडान् निघ्नन् बध्येद्यन् पशून् राजा कुमारवनमाविशत् मेरोरधस्थले दिव्यं मन्दारुद्रम् अराजितम् अशोककलिताकीर्णं बगुळैरधिवासितं सकलैस्तालैस्तमालै चकं चम्बगैपनसैस्तदा आम्रेणीर्पैर्मधुकैश्च माधवी मण्डपावृतं नाडिमैर्नाळिकेरैश्च कदलीखण्डमण्डितं यूधिकामालती कुन्द पुष्पवल्ली समावृतम् हंसकारान्दव्यकीर्णं कीचकध्वनिनादिदं भ्रमराळिरुदारामं वनं सर्वसुखावहं दृष्ट्वा प्रमुदितो राजा सुद्युम्नः सेवकैर्वृतः वृक्षान् सुपुष्पितान् वीक्ष्य कोकिलारावमण्डितान् प्रविष्टस्तत्र राजर्षिः स्त्रीत्वमापक्षणा ततः अश्वोऽपि बन्धवा जात चिन्ताविष्टः स भूपति किमेतद्दिति चिन्तार्थ चिन्त्यमानः पुनः पुनः दुःखं बहुतरं प्राप्तः सुदुप्न्यो लज्जयान्वितः किं करोमि कथं यामि गृहं स्त्रीभावसंयुतः कथं राज्यं करिष्यामि केन वा वञ्चितो ह्यहं ऋषय ऊजुः सूदाचर्यमिदं प्रोक्तं त्वया यल्लोकमर्षणः सुद्युम्नस्त्रीत्वमापन्नो भूपतिर्देवसन्निभः किं तत्कारणमाचक्ष वने तत्र मनोहरे किं कृतं तेन राज्ञा च विस्तरं वद सुव्रता सूत उवाच एकदा गिरिशं द्रष्टुं ऋषयः सनकादयः दिशो विधिमिराभासा कुर्वन्तः समुपागमन् तस्मिंश्च समये तत्र शङ्करप्रमदायुधः क्रीडासक्तमहादेवी विवस्त्रा कामिनी शिवा उत्सङ्गे संस्थिता भर्तुः रममाणो मनोरमा तान् विलोक्याम्बिका देवी विवस्त्रा व्रीडिता भृशं भर्तुरङ्गात् समुत्थाय वस्त्रमादाय पर्यदात् लज्जाविष्टा स्थिता तत्र वेपमानादिमानिनी ऋषयोऽपि तयोर्वीक्ष्य प्रसङ्गं रममाणयोः परिवृत्य युयुत्सूर्णं नरनारायणाश्रमं ह्रीयुतां कामिनीं वीक्ष्य प्रोवाच भगवान् हरः कथं लज्जातुरासि त्वं सुखं ते प्रकरोम्यहम् अद्य प्रभवृदि यो महात् पुमान् कोऽपि व्यारानने वनच्चं प्रविदेशेदात् स वै योषित् भविष्यति इति शप्तं वनं तेन ये जानन्ति जना क्वचित् वर्जयन्ति हते कामं वनं दोषः सम्यदृग्मद् सुद्युम्नस्तु तदज्ञातात् प्रविष्टः सचिवैः सह तदैव स्त्रीत्वमापन्नः तैः सखेदीन संशयः चिन्ताविष्टः स राजर्षिर्न जगाम गृहं ह्रियां विचचार बहिः सन्मात् ध्वनद्देशादिदस्ततः इळेदि नाम सम्मात्राप्तं स्त्रीत्वेतेन महात्मना विचरन् तत्र सम्प्राप्तो बुधः सोमः सुदो युवा स्त्रीभिः परिवृतां तां तु दृष्ट्वा कान्तां मनोरमां हावभावकलायुक्तां चगमे भगवान् बुधः सापि तं चगमे कान्तं बुधं सोमसुदं पतिं संयोगस्तत्र संज्ञातः तयोः प्रेम्णा परस्परं स तस्यां जनयामास पूरुररवसमात्मजं सापसूतसुदं बाला चिन्ताविष्टो वने स्थिता सस्मार स्वकुलाचार्यं वसिष्ठं मुनिसत्तमं स तदास्य दशा दृष्ट्वा सुद्युम्नस्य कृपान्वितः अतोषय महादेवं शङ्करं लोकशङ्करं तस्मै स भगवान् तुष्टः प्रदद्धौ वाञ्छितं वरं वसिष्ठः प्रार्थयामास
पुंस्त्वं राज्ञप्रियस्यः शङ्करस्तु निजां वाचं वृतां कुर्वन्नु वाचसा मासं पुमांस्तु बभिदा मासं स्त्रीभिर्भूपदी किल इत्थं प्राप्य वरं राजा जगामस्वगृहं पुनः चक्रे राज्यं सधर्मात्मा वसिष्ठस्याप्यनुग्रहात् स्त्रीते तिष्ठति हर्मेष्यु पुंस्त्वे राज्यं प्रशास्ति च प्रजा तस्मिन् समुद्विग्ना नाप्यनन्दन् महीपतिं काले तु यौवनं प्राप्तः पुत्रपूरुरवास्तदा प्रतिष्ठां नृपतिस्तस्मै दत्त्वा राज्यं वनं ययौ गत्वा तु तस्मिन् वने रम्ये नानाद्रुमसकाकुला नारदान् मन्त्रमासाद्य नवाक्षरमनुत्तमम् जजाभमन्त्रमत्यर्थं प्रेमपूरितमानसः परितुष्टा तदा देवी सगुणा तारिणी शिवा सिंहारूढा स्थिता चाग्रे दिव्यरूपा मनोरमा वारुणीपानसम्मत्ता मदाकूर्णिदलोचना दृष्ट्वा तां दिव्यरूपां च प्रेमाकुलिदलोचनः प्रणम्य शिरसा प्रीत्या तुष्टाव जगदाम्बिकाम् इळोवाच दिव्यं च ते भगवति प्रतिदं स्वरूपं दृष्टं मया सकललोकहितानुरूपं वन्दे त्वन्दङ्घ्रिकमलं सुरसङ्खसेव्यं कामप्रदं जननि चाभिविमुक्तिदं च को वेति ते च भुवि मर्त्यदनुकामं मुह्यन्ति यत्र मुनियश्च सुराश्च सर्वे ऐश्वर्यमेतदखिलं कृपणे दयां च दृष्ट्वैव देवी सकलं किल विस्मयो मे शम्भुर्हरिकमलजो मकवारविश्च वित्तेशवह्निवरुणा पवनश्च सोमः जानन्ति नैव वसवो कीर्ति ते प्रभावं बुद्धेत् कथं तव गुणानुगणात् मनुष्यः जानाति विष्णुरमिदद्युतिरम्ब साक्षात् त्वां सात्विकी मुदजितां सकलार्थदां च को राजसीं हर उमा किल तामसीं त्वां वेदाम्बिकेन तु पुनः खलु निर्गुणां त्वां क्वाहं सुन्दरमदितरप्रतिमबभावः क्वायं तवानिधिनि पुण्यो मयि सुप्रसादः जाने भवानि चरितं करुणासमेतं यत्सेवकांश्च दयसे त्वयि भावयुक्तान् वृत्तस्त्वया हरिरसौ वनजेयशापि नैवाचरत्यपि मुदं मधुसूदनश्च पादौ तवावि पुरुषः किल पावकेन कृत्वा करोति च करेण शुभौ पवित्रौ वाञ्छत्यको हरिरशोक इवाधिकामं पादाकदिं प्रमुदितः पुरुषः पुराणः तां त्वं करोषि ऋषिदा प्रणदं च पादे दृष्टापदिं सकलदेवनुदं स्मरार्थं वक्षस्थले वसति देव सदैव तस्य पर्यङ्गवत्सु चरिते विपुलेति शान्ते सौदामिनीव सुकने सुविभूषिते च किं तेन वाहनमसौ जगदीश्वरोऽपि त्वं चेचकासि मधुसूदनमम्बकोपात् नैवार्चितोऽपि स भवेत् किल शक्तिहीनः प्रत्यक्षमेव पुरुषं स्वजनास्त्यजन्ति शान्तं श्रियोत्सतिमतीव गुणैर्वियुक्तं ब्रह्मोदयः नदु किं युवत्यो ये त्वत्पदाम्बजुहनैर्शमयाश्रयन्ति मन्ये त्वयेव विहिता खलु ते पुमांसः किं वर्णयामि तव शक्तिमनन्दवीर्ये त्वं नापुमान चम्पुमानि दिग्मे विकल्पो या कासि देवि सगुणा ननु दुर्गुणा वा त्वां त्वां नमामि सततं किल भावयुक्तो वाञ्छामि भक्तिमचलां त्वयि मादरं तु सूत उवाच युधिस्तु महीपालो जगाम शरणं तदा परितुष्टा ददौ देवी तत्र सायुज्यमात्मनि सुद्युम्नस्तु तदप्राप पदं परमगं स्थितं तस्या देव्या प्रसादेन मुनिनामपि दुर्लभम् इति श्रीदेवी भागवते प्रथमस्कन्धे 12ोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द थैंक यू।